संस्कृताय मित्राणि स्वागतमस्ति भवतां भवतीनां च स्वधर्मां श्रोतुं साम्प्रतं स्वधर्मा श्रूयन्त ज्ञानवाप्यां पूजा आरब्धा वाराणसी काशी विश्वनाथ मन्दिरस्य पार्श्वस्थस्य ज्ञानव्यापी प्रार्थना मन्दिरस्य अधस्तरे विद्यमाने श्रृंगार गौरी देवालये बुधवासरे मध्यरात्रो एव पूजा आरब्धा मंडल न्यायालयेन पूजायै अनुमतिः दत्ता वर्तते। अनुमतिदानात् 8 घण्टाभ्यः अनन्तरमेव पूजा प्रारब्धा। पूजा समये काशी विश्वनाथ देवालयस्य पञ्चार्चकाः न्यायालये आवेदना कर्तुः व्यासपीठकस्य कुटुम्बसदस्याः उपस्थिताः वर्तन्त। 31 वर्षाणाम् अनन्तरं पूजारम्भः सञ्जातः। पूजा विचारमधिकृत्य काशी विश्वनाथ मन्दिरस्य विश्वस्त मण्डलस्य अध्यक्षः नागेन्द्र पाण्डे वर्यः न्यायालयस्य आदेशानुसारेण देवालयस्य समीपे निबन्धावरोधकान् अपकर्तुं स्थलीय प्रशासनं विज्ञापितवन्तः। तत्क्षणेव ते आगत्य अपाकुर्वन्। तदनु अधस्तरस्थ देवालयं शुद्धीकृत्य रात्रो 10 वादनात् आरभ्य प्रातः 3 वादनपर्यन्तं श्रृंगार गौर्याः गणेशस्य च प्रथम पूजाम् अकुर्म। 31 वत्सराणाम् अनन्तरं पूजाकरणं सन्तृप्तिम् अजनयत् इति अवादीत्। केचन कार्यकर्तारः गदौल्या चतस्रमार्गे फलके विद्यमाने ज्ञानवापी मस्जिद फलकं परिवर्त्य ज्ञानवापी मंदिरमिति पत्रस्य लेपनम् अकुर्वन्। श्रोतारः अग्रे सरामः। हेमंत सोरेन आवेदना तिरस्कृता। रांची अक्रमधनस्य वर्गान्तर प्रकरणे ईडी निर्देशनालयः स्वस्य बन्धनं कृतवान् इति प्रश्नं कृत्वा झारखंड मुख्यमंत्री हेमंत सोरेन आवेदनां सर्वोच्च न्यायालयम् अर्पयत्। तद्विचारणं कर्तुं सर्वोच्च न्यायालयः निराकरोत्। न्यायमूर्तिना संजीव खन्ना, एम सुंदरेश बेला, एम त्रिवेदी एतैः युतं न्यायपीठम् आवेदनकर्ता एतावता झारखंड उच्च न्यायालये रीट आवेदनाय अद्यतां प्रादात् इति असूचयत्। तत् इतोपि अवशिष्टं प्रकरणस्य त्वरया विचारणायै विनिमयाय च प्रष्टुं तस्मै मुक्तं भवति इति अवदत्। श्रोतारः अग्रे सरामः। गोपालैः चीना सेनायै शिलाक्षेपणं लद्दाख चीनादेशस्य सैनिकाः भारतस्य सीम्नि प्रविश्य भायनं कृतवन्तः इति कुपिताः भारतीयाः गोपालाः तैः सह वाक्समरं कृत्वा शिलाक्षेपणम् अकुर्वन्। तस्मात् चीना सैनिकाः प्रत्याधावन्। इति घटना लेह मण्डलस्य चुलसुर प्रदेशे अघटत्। एतद् घटना दृश्यानि लेह नगरपालिकायाः सदस्याः सेरि नम्ग्याल माध्यमान् व्यतरत्। परं चीना सैन्यम् एतत् नाङ्गीकरोत्। स्वप्रदेशे भारतीयाः गोपालाः गोचारणं कुर्वन्तः आसन् इति असूचयत्। घटनां द्रष्टुं जनवरी 11 दिनाङ्के लेहमण्डलस्य जिलाधिकारी घटनास्थलं सन्दर्श्य अपश्यत्। एतद्विषये केन्द्रगृह सचिवालयं प्रत्यपि वृत्तं सूचितम्। संचालकः नियुक्तः। लखनऊ राहुल गांधी वर्यस्य नेतृत्वे संचलन्ती भारत न्याय यात्रा उत्तर प्रदेश राज्ये यशस्विनी भवेत् इति धिया कांग्रेस पक्षः तत्र संचालकान् न्याययुङ्क्त तत्र संचालकान् न्याययुङ्क्त। कांग्रेस पक्षस्य राज्य घटकस्य अध्यक्षः अजय राय भूतपूर्व सांसदं पीएल पूनिया वर्यं संचालक रूपेण न्याययुङ्क्त। शासिका अनुराधा मिच्छा सह संचालिका रूपेण नियुक्तास्ति इति पक्षस्य वक्ता मणिराहीभिः अब्रवीत्। भारत न्याय यात्रा फेब्रुवरी मासस्य 14 दिनाङ्के चंदौली मंडलात् उत्तर प्रदेश राज्ये प्रविच्छति। 11 दिनपर्यन्तम् उत्तर प्रदेशे चलन्ती यात्रा 20 मंडलानि प्रविश्य निर्गमिष्यति। यात्रावसरे राहुल गांधी पक्षस्य ज्येष्ठ नायकैः सह बहुत्र सार्वजनिक
सार्वनविकश नविक्षभाषु भागं वक्ष्यते। श्रोतार अद्यतनीया वार्ता अत्रैव समाप्यते। मिलामः पुनः अभिनववार्ताभिः सह श्वः। तावत् मङ्गलं भवतु। जयतु संस्कृतं, जयतु भारतम्।